श्री दुर्गाय नमः। अथ श्री दुर्गा सप्तशती प्रथमोऽध्यायः। विनियोगः। ओम प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्ति रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपम्। श्री महाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः। ध्यानम्। ओम खड्गं चक्रगदेषु चापपडिघां चूलं भुसुण्डिं शिरः शङ्खं सन्धतिं करे स्त्रीणयनां सर्वाङ्गभूषा वृत्तां नीलाश्मद्युतिमास्य पाददशकां सेवै महाकालिकां यामस्तौ तत्स्वपिते हरौ कमलजौ हन्तुं मधुं कैटभम्। ओम नमश्चण्डिकाय। ओम ऐं मार्कण्डे उवाच सावर्णी सूर्यतन्यो यो मनुः कथ्यतेष्टमः निशामे तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णीयस्तनयो रवे स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भव सुरथो नाम राजा भूत्समस्ते चितिमण्डले तस्य पालयतः सम्यक् प्रजापुत्राणि वौरसान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैर्भवद युद्धमति प्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोलाविध्वंसी विभर्जितः ततः स्वपुरा मायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततो मृगयाव्याजेन हृतस्वाम्यं स भूपतिः एकाकी हयमारूढः जगाम गहनं वनं स तत्राश्रममद्राचिद्विजवर्यस्य मेधसः प्रशान्तश्वापदाकिरणं मुनिशिष्योपशोभितं तस्थौ किञ्चित् कालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैर्सद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे सुरहस्ति सदा मद मम वैरी वशङ्यातः कान् भोगानुपलपस्यते ये ममानुगता नित्यं प्रसादधनभोजनः अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यशीलैस्तः कुर्वद्भिः सततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः स पृष्टस्तेन कस्तवं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात् त्वं दुर्मणा इव लक्ष्यसे इत्याकरण्येवचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्यः प्रस्रयावनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभाद् साधुभिः विहीनश्च धनैर्दारः पुत्रैरादाय मे धनं वरं भ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुता राजोवाच येरनिरस्तो भवान् लोभ्यः पुत्रदारादिभिर्धनः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः येह सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः प्रति स्वजनहार्दं च हार्दितेष्वेव मे मनः
किं मे तन्नाभिजानामि जानानपि महामते यत् प्रेम प्रवन्नं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्य मनस्तेष्वप्रीतिसु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितो विप्रतं मुनिं समुपस्थितौ समाधिर्णां वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तुतौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथाः काचिच्चक्रतुर्वैश्य पार्थिवौ राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं च द्वावप्यन्त्यन्दुःखितो दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसो तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढताडिसृवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभागयाति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यसृष्टयः ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाच्छावचञ्चुषु कर्णमोक्षादूतान्मोहात् पीडयमानानपि क्षुधा मानुषा मनुजव्याघ्रसाभिलाषा सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेन संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिन्द्रा जगत्पते महामाया हरिश्चेष्टा तया सम्मोहृते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादा कृष्णमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतच्चराचरम् सहसा प्रसन्ना वरदा निर्णां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्चं किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिन्द्रा यदा विष्णुर्जगत्येकार्णविकृते आस्तीर्यशेषं भजत्कल्पान्ते भगवान् प्रभु तदा द्वावसूरो घोरो विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्दतो सनाभिकमले विष्णुः स्थितो ब्रह्मा प्रजापति दृष्ट्वा तावसूरो चोग्रो प्रसुप्तं च जनार्दनं तुष्टाव योगनिन्द्रा तामेकाग्रहृदया स्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निन्द्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मोवाच
त्वं स्वाहा त्वं स्वधा त्वं हि वखट्कारः स्वरात्मिका सुधा त्वं चरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वय्येत् धाड्यते विश्वं त्वय्येत् सृज्यते जगत् त्वय्येत् पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीसत्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टि अस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोड़ा गदिनी चक्रिणी तथा शंखिनी चापनी बाणभुसुंडी पडिघायुधा सौम्या सौम्यतरा शेष सौम्येभ्यः स्वति सुंदरी पराप्राणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किं अस्तु यसे तदा यया त्वया जगत् स्रष्टा जगत्पात्यति यो जगत् सोऽपि निन्द्रावशं नित्यः कस्त्वां अस्तोतु मिहेश्वरः विष्णुः शरीरग्रहणमहमिशान एव च काडितास्ते यतो तस्त्वां कः अस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावे स्वैरुदाडैर्देवी संस्तुता मोहयैतो दुराधर्षावसुरो मधुकैटभो प्रबोधं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवम् अस्तुता तदा देवी तामसी तत्र वेधसा विष्णुः प्रबोधनार्थाय निहन्तुं मधुकैटभो नेत्रास्य नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थो च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हिषयन्नात्ततः स ददृशे च तौ मधुकैटभो दुरात्मानवति वीर्यपराक्रमो क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमो समुत्थाय ततस्थाभ्यां ययुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभु तावप्यतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरो स्मत्तो व्रियतामिति केशवं श्रीभगवानुवाच भवेत्तामद्य मे तुष्टो मम वध्याबुभावपि किमन्येन वरेणात्र एतावद्धिवृत्तं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेच्छनः आवां जहिना यत्रोड्विसलिलेन परिप्लुप्ता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघिने शिरसि तयो एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ तत्सत् श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमोऽध्यायः।